तेरी दया मार्ग पर चला दाता हमारे बुद्धि को श्रेष्ठ मार्ग पर चला भर्गो देवस्य धीमहि धियो यो न प्रचोदयात्। देव सवितर्दुरितानि पराशुभक्तेत आसीत् सदा धारा पृथिवीं व्यामृतेमन् तस्मै देवाय हविषा विधेम यः आत्मनावलदाय सविष उपासते अशिषन्नस्य देवः यस्य छाया अमृतं यस्य मृतुः तस्मै देवाय हविषा विधेम ॐ यः प्रागः यः ईशे अस्य द्विपद चतुष्पदः तस्मै देवाय हविषा विधेम
ॐ प्रजापतेन तदेतानेन दिशाजातानि परिता बभूव यत्तामास्ते जुहुमस्तनमस्तु वयं श्यामपतयोरयिनाम् ॐ सनर्बन्धोर्जनिता सविधाता धामानि वेदभुवनानि अग्नेन यशुपथाराय यस्मात् दिशानि देवदैनानि बुद्धान् आशीर्वाद दीजिए।